स्वस्ति मध्ये ऋषिगणेभ्यो नमः। यतः समस्तदेवताभ्यो आसनं नमः, पादासनं नमः, आद्यं नमः, धूपदन्तप्रहारं पुष्प मुखपदार्थे सर्वाभरणार्थे ब्रह्मपुष्पाणि समं नास्ति पृथिव्यां वहन्ति वर्षः विदहन्ति पाप तृणानि खाद्य अमृतं सरन्ति विप्राय भवद्याः कुलबुद्धिहेतु। भूमाता चरणाकुले ध्यानपुष्पाञ्जलिं समर्पयामि। नमो नमः। ओम ब्रह्मणं ब्रह्मणं ब्रह्म वचस्यायोता महाराजन सुरभि सर्वदुर्गा व्यवहार भावराजं ब्रह्मणे नमः। ब्रह्मणे मालायामि। ब्रह्मणे प्रागच्छ यः यति स्वतन्नभिजं नमः। ब्रह्मणे बलासनं नमः।